ॐ गणानान्त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनस्रण्वन्नोतभिस्सेदसादनौ श्रीमहागणाधिपतये नमः। अथ सूर्योपनिषत्। ॐ भद्रं कर्णे विसृणुयाम देवाः भद्रं पश्ये माक्षभिर्यजत्राः स्थिरैरङ्गैः स्वस्थवागं सस्तनोभिः व्यसेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्रस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टरेभिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्तिश्चान्तिश्चान्तिः। ॐ अध सूर्य अधर्वाङ्गिरसं व्याख्यास्यामः ब्रह्मा ऋषिः गायत्री छन्दः आदित्यो देवता हंसः सोऽहमग्निनारायणयुक्तं बीजौ रुल्लेखा शक्तिः वियदाति सर्गसंयुक्तं कीलकौ चतुर्विधपुरुषार्थसिद्ध्यर्थे विनियोगः षट्स्वरारूढेन बीजेन षडङ्गरक्ताम्बुजसंस्थितौ सप्तास्वरधिनं हिरण्यवर्णां चतुर्भुजौ पद्मद्वयाभयवरदहस्तं कालचक्रं प्रणेतारौ श्रीसूर्यनारायणय एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहे धियो यो नः प्रचोदयात्। सूर्य आत्मा जगतस्तष्टुसश्च सूर्याद्वये खल्विमानि भूतानि जायन्ते सूर्याद्यज्ञः पर्जन्यो नामात्मा। नमस्ते आदित्य त्वमेव प्रत्यक्षं कर्म कर्तासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेवं प्रत्यक्षं विष्णुरसि त्वमेवं प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षं मृगसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षमधर्वासि त्वमेव सर्वं छन्दोऽसि। आदित्याद्वायुर्जायते आदित्या भूमिर्जायते आदित्यादापो जायन्ते आदित्या ज्योतिर्जायते आदित्यात्योमदिशो जायन्ते आदित्याद्देवा जायन्ते आदित्याद्वेदा जायन्ते आदित्यो वा एष एतन्मण्डलं तपति असावादित्यो ब्रह्म। आदित्योऽन्तःकरणमनोबुद्धिः चित्ताहङ्काराः आदित्यो व्यासः समानो दासोपानः प्राणः आदित्यो वै श्रोत्रत्वक्षुक्षुरसनघ्राणाः आदित्यो वै वाक्पाणिपादपायुपस्थाः आदित्यो वै शब्दस्पर्शरूपरसगन्धाः आदित्यो वै वचनादानागमनविसर्गानन्दाः आनन्दमयो विज्ञानमयो विज्ञानघन आदित्यः। नमो मित्राय भानवे मृत्योर्मा पाहि व्राजिष्णवे विश्वहेतवे नमः। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तो सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातुनः। आदित्याय विद्महे सहस्रकिरणाय धीमहे तन्नः सूर्यः प्रचोदयात्।
सविता पश्चाता आ सविता पुरस्ता आ सवितो तराता आ सविता धराता आतो सविता न सुवतो सविता नो रासताम दीर्घमायुः ओमित्येकाक्षरम् ब्रह्मा गृणीरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि एतस्यैव सूर्यास्य अष्टाक्षरो मनुः यः सदा हरिहरर्जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति सूर्याभिमुखो जप्त्वा महाव्याधिभयात् प्रमुच्यते अलक्ष्मीर्नश्यति अभक्ष्य भक्षणात् पूतो भवति अगम्यगमनात् पूतो भवति पतित संभाषणात् पूतो भवति असत् संभाषणात् पूतो भवति मध्याह्ने सूर्याभिमुखः पठेत् सज्जोत्पन्न पञ्चमहामातकात् प्रमुच्यते सैषा सावित्रीं विद्यां न किञ्चिदपि न कस्मैश्चित् प्रशंसयेत् एतां महाभागः प्रातः पठति स भाग्यवान् जायते पशून्विन्दति वेदार्थं लभते त्रिकालमेतद्यप्त्वा क्रतुशतफलमाप्नोति अस्तादित्ये जपति स महामृत्युं तरति स महामृत्युं तरति य एवं वेद इत्युपनिषत् ॐ शान्तिः शान्तिः शान्तिः।